राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Ram Ram Ram. Welcome to all of you. I guess this is our 26th class. Rashmi दृश्यते वा? स्क्रीन् दृश्यते वा? आं दृश्यते। कैमरा अपि दृश्यते वा? It's showing. आं दृश्यते। तत्र फुल् स्क्रीन् मध्ये नास्ति सर्। Swagatam to all of you. Welcome to all of you for the 26th class of the Chanting Vishnu Sahasranam Stotram. My sincere salutations to all the elderly scholars who are in this journey with us, and dhanyavadaha. Thank you for all of you for joining today's class. My apologies. Last week, due to other work, I couldn't do the class. My apologies. Hope all of you did the practice well in the last class, in the last week also. Dhanyavadaha. What we will do today is we have finished learning 100 shlokas in the Vishnu Sahasranama. So we'll do the Dhyana shlokas, chant the 1 to 100 shlokas, and then learn. Depending on the time, we will learn to we'll try to learn 101 to 108, which could complete the 1000 names Sahasranama of Vishnu. And then from next class onwards we can start with the Phalashruti, assuming that we will complete all the 8 shlokas today. That's what is planned for today. With that we will start chanting. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ ध्यानम्। क्षीरोदन्वत्प्रदेशेषु च मणिविलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः।
भूःपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवन वपुषं विष्णुमीशन्नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रदेयो हृषीकेशः पद्मनाभो मरः प्रभुः विश्वकर्मा मनुस्पृष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्ति ककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनास्तत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशुरा बभ्रुर्विश्वयोनिःश्रुतश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः श्रुतिरूर्जितः अतीन्द्रः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महात्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक्
महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विशुतात्मा सुरारिः गुरुर्गुरुतमो धामस्तस्य इषु एकनिमिषम् अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्वग्वीवाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टगच्छुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिवुष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः युद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्तेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वीर्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्
मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तः शक्रगदाधरः वेधास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिश्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः सत्कतिस्सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनेयो नलः दर्पः दर्पदो दृप्तः दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकस्य वः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीलचलश्चलः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजोज्जन्
सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरस्तुन्दः रत्ननाभस्तुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तः महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः सहस्रार्चः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यः भयकृद्भयनाशनः अणुर्बृहत्युषस्थूलः गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्थ्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षः दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः धन्यवादः. Maybe some of you would have noticed there is a slight change in the way we are chanting today, the Vishnu Sahasranama shlokas that we learned. So the first two panelists, what they were doing were they were joining the entire, they were chanting the entire line together. Let's say, for example, here in the shloka, Viraha Rakshana Samtaha Jivanah Paryavastitaha. That's how we have learned. But when they were chanting Viraha Rakshana Samto Jivanah Paryavastitaha, that's the next level. That's how. So when we are chanting, so whenever you hear chanting in any of the places, either in the temple or in any of the recordings, that's how it is chanted. That it is the entire line is chanted. Now that all of us have learned to pronounce the shlokas and pronounce the words, so moving forward, what we will do is we will start reading the chanting the entire line together. So what we will do is next week, assuming that we will complete all the 108 shlokas today, next week I will chant all the 108 shlokas in the way it is you will hear in any of the recordings, or it is chanted in the temple, like in the complete full line. Maybe I will take this line, this shloka: akrurah peshalo daksho dakshinah kshamina dakshinah kshaminam varah vidvattamo vitabhayah punya shravana kirtanah. That's how the entire line is pronounced. So we will chant the shloka next week
I will chant the entire from shloka 1 to shloka 108 in the next week, so that you can also follow. What I guess this way it is also the script is also already there on the home page. You can download it. I will also ensure that in case if it is not, it is uploaded so that you can download, and it will be easy for you for us to chant the entire line. That's how we will chant moving forward from the next class. Dhanyavadah. We will start with the new shloka issue. अनाधिर्भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः don't extend the ruchirangadah रुचिराङ्गदः जननो जन्मादिः जननो जन्मादिः जननो जन्मादिः भीमो भीमपराक्रमः भीमो भीमपराक्रमः विवारम second time issue. भीमो भीमपराक्रमः भीमो भीमपराक्रमः. Let us to note in this shloka anadir bhurbhuvah. There are two mahapranas are there. Please note that bhurbhuvah, that's how it is pronounced. Lakshmihi, this is dirgha. Lakshmihi suviro ruchirangadaha. Then in the second line, Bhimo Bhima Parakramaha. Bha is Mahaprana. Again, Bhima Parakramaha. Bha is Mahaprana. Note these Mahapranas when you're chanting this shloka. Anadirбhurбhuvo Lakshmihi Suviro Ruchirangadaha. Issue, you're on mute. अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मादिः भीमो भीमपराक्रमः जननो जन्मादिः भीमो भीमपराक्रमः जननो जन्मादिः भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मादिः भीमो भीमपराक्रमः. अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मादिः भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मादिः भीमो भीमपराक्रमः. उत्तमम्. विभु विभा आधारनिलयो धाता आधारनिलयो धाता आधारनिलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः
ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः let us to note in this shloka Adhara, dha is Mahaprana, Nilayo dhata adhata. Dha is again Mahaprana. Pushpahasaha prajagaraha, Pushpahasaf prajagaraha. So Fakara comes there, Pushpahasaf prajagaraha. In the second line, Urdhva, dha is Mahaprana, then Urdhvagaha satpathacharaha. Urdhva, Visarga followed by Sakara, Urdhvagas satpathacharaha. Additional Sakara comes there. Satpathacharah, tha is Mahaprana. Urdhvagas satpathacharah. That's how it is chanted. Then in the last pada, Pranadaha Pranavaha Pranadah Pranavaha. Again, Pranavaha Panaha Pranavah Panaha. Please note this, all these letters while chanting this shloka. Adharanilayo dhata pushpahasaf prajagaraha. आधारनिलयो धाता पुष्पहासः प्रजागरः आधारनिलयो धाता पुष्पहासः प्रजागरः Vibha tatra. There I can't clearly hear pushpahasaf prajagaraha. पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः ऊर्ध्वघः सत्पथाचारः प्राणदः प्रणवः पणः. ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वघः सत्पथाचारः प्राणदः प्रणवः पणः. आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः रश्मि. प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः In this shloka, note pranabhrit, bha is mahaprana, and then in the second line tattvam tattva videkatma, since anuswara is followed by takara, additional nakara comes there when we join and chant tattvan tattva videkatma. That's how it is chanted, tattvan tattva videkatma. Note these two while chanting the shloka. Pramanam prananilayah pranabhrit प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः तत्त्वं तत्त्वविदेकात्मा
जन्म मृत्युचरातिगः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरातिगः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः इषु भूर्भुवस्वस्तरुस्तारः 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 सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः Let us to note in this shloka are the first three letters. Bhur Bhuvah. There are two Mahapranas in this beginning itself, both Bha Mahaprana, Bhur Bhuvah. Then Bhur Bhuvah for Visarga followed by Sakara, Bhur Bhuvasvastarustarah. So additional Sakara comes there. So please note this while chanting this shloka. Bhur Bhuvasvastarustarah. That's the one thing that you need to know. And in the second line, yajno, that yajna needs to be pronounced correctly. Yajno yajnapatir yajva yajnango yajnavahanah. That's how it is pronounced. Bhurvuvasvastarustarah savita prapitamahah. भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः. There additional p is not required. Savita prapitamahah. सविता प्रपितामहः सविता प्रपितामहः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. विभा यज्ञभृत्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः.
यज्ञभुग्यज्ञसाधनः यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् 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 अन्नमन्नाद एव च अन्नमन्नाद एव च अन्नमन्नाद एव च in this shloka there is many times yajna is repeated. Please pronounce it correctly. Yajna, that's how it is pronounced. Yajna brita, yajna krita, yajni, yajna bhuk, yajna sadhanah, yajnanta krita, yajna guhyam. So many yajnas are there. Please pronounce it correctly. Then apart from that, yajna bhrid, bha is mahaprana, yajna bhug, bha is again mahaprana, yajna sadhanah, dha is mahaprana. Note these things while chanting this shloka. यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञभृत्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च रश्मि आत्मयोनिस्वयं जातः आत्मयोनिस्वयं जातः आत्मयोनिस्वयं जातः वैखानः सामगायनः वैखानः सामगायनः वैखानः सामगायनः देवकीनन्दनः स्रष्टा देवकीनन्दनः सृष्टा देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः क्षितीशः पापनाशनः क्षितीशः पापनाशनः So in this shloka, Atmayonihi Swayan Jataha, Visarga followed by Sakara, Atmayonis Swayan Jataha, additional Sakara comes there. Then Vaikhanaha, Kha is Mahaprana. Then Vaikhanaha Samagayanaha, again Visarga followed by Sakara, Vaikhana Samagayanaha. That's how it is pronounced. In the second line, Devaki Nandanaha Srashta, Devaki Nandana Srashta, additional Sakara. Then in the last pada, Kshitishaha Papanashanaha, Kshitishah Papanashana, since Visarga is followed by Pakara. Note all these while chanting this shloka. Atmayonisvayam jataha Vaikhanas samagayanah आत्मयोनिस्वयं जातः वैखानः सामगायनः आत्मयोनिस्वयं जातः वैखानः सामगायनः Devaki Nandana Srashta Kshitishah Papanashanaha देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः
देवकी नन्दनस्रष्टा क्षितीशः पापनाशनः आत्मयोनिस्वयं जातः वैखानः सामगायनः देवकी नन्दनस्रष्टा क्षितीशः पापनाशनः आत्मयोनिस्त्वयं जातः वैखानः सामगायनः देवकी नन्दनस्रष्टा क्षितीशः पापनाशनः आत्मयोनिस्त्वयं जातः वैखानः सामगायनः देवकी नन्दनस्रष्टा क्षितीशः पापनाशनः इषु शङ्खभृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः शार्ङ्गधन्वा गदाधरः शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः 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 सर्वप्रहरणायुधः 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 In this shloka, let us note Shankha Kha is Mahaprana, Bhra is also Mahaprana. I have not highlighted, I will highlight later. Bha is also Mahaprana. Shankha Bhrinnandaki, that's how it is pronounced. Chakri Sharngha Dhanva. While pronouncing this, there are three letters here. Sha, Rikara is there, Sharnga, Nga is there, and then Ga is there. Sharnga Dhanva, Dha is Mahaprana. So we have to pronounce all the letters clearly. Sharnga Dhanva, that's how it is pronounced. Gadadharaha, Dha is Mahaprana. Rathanga, Tha is Mahaprana. Again, Nga and Ga, both the letters are there. Pani Rakshobhyaha, Bha is Mahaprana. Sarva Praharana Yudhaha, Dha is Mahaprana. Note all these letters while chanting this shloka. शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति विभा
वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी शङ्खी च नन्दकी श्रीमान्नारायणो विष्णुः श्रीमान्नारायणो विष्णुः श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु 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 Things to note, letters to note in this shloka are again Sharngi is there. We have to pronounce all the three letters Ra, Ng, Ga. Sharngi. That's how it is pronounced. And in the next word, Shankhi, Kha is Mahaprana. Ensure it is pronounced. Chakri Chanamdaki, Shriman, Narayano, Vishnu, Vasudevo, Bhirakshatu. Bha is Mahaprana. Pronounce it correctly. That is that those two are the three are the main to notice. Vanamali Gadisharngi, Shankhi Chakri Chanandaki. वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु वो नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति Rashmi. Now we will chant all the 8 shlokas that we learnt today. अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः
प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातः वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः आत्मयोनिस्वयं जातः वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओन्नम इति शङ्खभृन्नन्दकी चक्रे शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओन्नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ओन्नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ओन्नम इति Dhanyavadah. As announced earlier, so in the next class, we will be chanting from the first sloka till the 108 sloka. All the slokas we will be chanting. Please ensure that you attend. I know that it is almost close to the time, but maybe we'll have 10 minutes more. And whoever wants to, of course, whoever wants to leave, feel free to leave, but whoever wants to practice, you can raise your hands. Maybe we'll have 10 more minutes of class, and whoever wants to practice can practice the 8 shlokas that we learned today from 101 to 108. You can start raising your hands, but feel free, others who have other things to catch up with, please feel free to leave. Absolutely no problem. But whoever wants to practice can stay for maybe 10 more minutes. We will practice and then we can leave. Okay, with that we will start. Okay, Mahesh Kumar RVK. Anadhir Bhurbhuvah. Ram Ram. Anadhir Bhurbhuvo Lakshmi Subiro Ruchirangadaha Janano Janajanmadihi Bhimo Bhima Parakramaha. Uttamam. Just small input.
I didn't hear Lakshmi Visarga there. I'm not sure if you pronounce, which is good. Lakshmi, then maybe you can give little more stress on Mahaprana. Bhimo Bhima Parakramaha. Can you chant once again? Okay. अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः. उत्तमं, धन्यवादः. प्रमोद केएम आधार. नमो नमः महोदय. नमो नमः. नमो नमः. आधार निलयो धाता. आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्रणदः प्रणवः पणः. उत्तमम्, अत्युत्तमं, धन्यवादः. अशोक गुड्सूर्कर् प्रमाणं प्राणनिलयः. You are on self mute. Ashok Gudsurkar. Okay, is it okay? Yes, I can hear you now. Pramanam Prananilayah. Pramanam Prananilayah Pranabhrut Pranajivana Tattvam Tattva Videkatma Janma Mrityu Jaratiga. Once more I do. Pramanam Prananilayah Pranabhrut Pranajivana Tattvam Tattva Videkatma Janma Mrityu Jara. Sorry, Janma Mrityu Jaratiga. Small input. You said that you chanted Tattvam Tattva Videkatma, which is correct. But when we are joining and chanting, we say Tattvan Tattva Videkatma. You can try that, but otherwise it was perfectly okay. All other things were perfectly okay. Thank you. Yes, Dhanyawada. Thank you for this pointing out. Problem is I am not understanding still the when to use ma and when to use na. You said Tattvan Tattva Videkatma. I am doing Tattvam. Yes, I know that. But how to differentiate that I am not understood so far. Okay. So in this, I will tell you in this particular example. So whenever Anuswara is followed by any, even though we spoke about, we will not chant about the rules, etc. Vargiya Venjanani. When I say Vargiya Venjanani, Kakha Gaganga, Chacha Jajanya, Tata Dadana, Tata Dhadana, Papa Bhavama. Any of these letters, when the Anuswara is followed by any of these letters, the last letter of that varga, let's say for example in this, since ta is Anuswara is followed by ta, the last letter which is the Anunasika letter of ta varga is na, so nakara will come. Similarly, if Anuswara is followed by ka, then ka or ga, then nga will come. So that's how it is followed. So whenever it is the Anuswara is followed by any vargiya vyanjana, that is kha varga, cha varga, ta varga, ta varga, pa varga. The last letter, the Anunasika letter of that varga is how what is comes as an addition. Yeah, I understand. Thank you. I understood now. But suppose Tattvam Tattva means instead of Tattvam after that is followed by cha, means Tattvam, then cha is there. Then how to pronounce that? Cha cha ja jha nya, nya is there. Yeah. Cha will come. Sorry, cha cha ja jha nya is there. Nya along with cha will come. Nya and cha, ncha, it will come. That's how it comes. I think really thank you very much because I was not clear. I have seen your video of class 1 and class 2, but still I could not understand. That's why I am asking this. No problem, no problem. Definitely by practice it comes. Dhanyavadah. Dhanyavadah. Subramani. Bhurбhuvah. Ram. Bhurбhuvasvastarustarah Savita Prapitamaha Yajo Yajño Yajñapatir Yajva Yajñango Yajñavahanaha Bhurбhuvas. I would need go ahead. Example
first. If you could lead me, I can repeat after you. भूर्भुवस्वस्तरुस्तारः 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 सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः. Second line you chanted perfectly. Please go ahead. Yeah. यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. Uttamam. Very good. Very good. I Dhanyawad. have a question, Mahodaya. Please For go ahead. self-practice, are these documents shareable, or are there any video recordings of previous classes? All the previous classes have been uploaded in the course page. It is there. It is also there on the YouTube. It is uploaded in the YouTube. If you search for Vyoma chanting Vishnu Sahasranama Stotram, you will get all the videos of all the previous classes. It is also there on the home page. So in either of the place, you can definitely download all the previous class shlokas. Dhanyawada, Mahodaya. Dhanyawada. Uma K. यज्ञभृत. अस्तु जी. यज्ञभृत यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नमन्नादयेव च. उत्तमम् उत्तमम्. धन्यवादः. यस भवानी. Bhavani, you're on self mute. आत्मयोनिः स्वयं जातः वैकानः सामगायनः देवकी नन्दनः सृष्टा क्षितीक्ष पापनाशनः. उत्तमम्. Only small observation. I didn't hear kha mahaprana. Vaikhanah. Vaikhanah samagayana. Only that thing note. Otherwise it was perfectly okay. Vaikhanah samagayanah. Uttamam. Uttamam. That's all. Dhanyavadah. Radha Ram Mohan Shankha Brinnandaki. Namaste sir. Namaste. Shankha Brinnandaki Chakri Sharanga Dhanva Gadadharaha Rathanga Pani Rakshobhyaha Sarva Praharanayudhaha Sarva Praharanayudhavonnamaiti. Uttamam. Very good. Very good. Dhanyavadah. Kripalini BS Vanamali. वनमाली गदी शांकी शंकी चक्री चनंदकी श्रीमान नारायणो विष्णुः वासुदेवोऽभिरक्षतुः श्रीवासुदेवोऽभिरक्षतु ओं नमः इति. Uttamam. Just two small observations. It is Sharngi Ga. It is not Ka. I heard the Sharnki. It is not Sharnki. Sharngi Gakara. Sharngi. And then in Vasudevo Bhirakshatu. That's all. There is no Visarga there. It is not Vasudevo Bhirakshatuhu is not there. Vasudevo Bhirakshatu. That's all. Okay. Can you chant once again? Yes, sir. Vanamali Gadi Shankhi Shanki. Sharngi. One minute. It is Sharngi. Yes. There is no Mahaprana also there. Sharngi. One minute. Sharngi. Continue. Shankhi. Shanki Chakri Chanandaki Shriman Narayano Vishnuhu Vasudevo Bhirakshatuhu Shri Vasudevo Bhirakshatu. That's all. There is no Visarga there. Vasudevo Bhirakshatu. Shri Vasudevo Bhirakshatu Om Namah Iti.
Uttamam. Rajesh Vembu will go back to 101 again. Anadi Bhuvo. Sir, can I say Vanamali? Why you don't know the shloka? Okay, you can go to Vanamali. You can chant to Vanamali. Go ahead. Vanamali Gadi Shangi Shanki Chakri Chanandaki Sriman Narayano Vishnuhu Vasudevo Virakshatu Shri Very good. Vasudevo Virakshatu Om Namaiti. You have to know the difference between na, and those things. The practice, it will come definitely. Thank you. Dhanyavadaha. Chitra Tyagarajan. Namaste. Anadebur अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः. Uttamam. Dhanyavadaha. Mahoday, I have a question. Sure. Okay. In sloka number 104, you said after Savita Prapita Mahaka, we shouldn't have that pa sound heard, no? Savita. Correct. Why is that Savita so? Prapita Mahaha. No, you said that, but in other places we do have that that dikta, that sound, isn't it? We have to say pronounce that, isn't it? Correct. But Vitva why- is there why in you can- other places. In this place, it is not there. It is just pra. That's all. Prapita Mahaha. In this place, it is not there. Okay. Dhanyawad. Dhanyavada. Next is Bhushita Balaji. Adhara Nilayodhata. Adhara Nilayodhata Pushpa Prajakaраha Purgavaschakraha Satpathacharaha. Saptatacharaha It is not Sapta. Satpa. Satpathacharaha. Uttamam. Please practice more. In the coming classes, I'll ask again. Okay. Please practice nicely. Thank you. Anjana Devi. Pramanam Prananilayah. Pramanam Prananilayah Pranabhrit Pranajivanaka Tattvam Tattva Vitekatma Janma Mrityu Jaratigaha. Uttamam. Dhanyavadaha. Arti. Bhurbhuvaha. Arti, you are self-muted. Bhurbhuvaha. Looks like not there. Okay. Okay, Arti, you can chant now. Bhurbhuvaha. We can't hear you. I'm not sure if you're chanting. Can you hear me? Yes, I can hear you. Yeah, go ahead. भूर्भुवस्ववस्तरुस्तारस् स्ववितप्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः. Uttamam. The only this word you need to pronounce correctly. Swastarustaraha. Swastarustaraha. Can you chant only that word? Swastarustarus.
Correct. Swastarustarah. Dhanyavadah. Dhanyavadah. Bamini Rajagopalan. Yajnabhrit. Ram sir. Ram. Yajnabhrit. Yajnabhrit Yajnakrit Yajni Yajnabhuk Yajnasadhanah Yajnantakrit Yajnaguhyam Annamannada evacha. Dhanyavadah. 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 Chanchal Vadva Atmayonihi. Chanchal Vadva, you are on self-mute. Atmayoni Swamjata Vakhana Samagayana Devaki Nandana Srishta Kshitisha Papanashana. Uttamam. Ramji. Ram. Harini Bharat Shankhabrindaki. शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नम इति. In the Sarva Praharana Yuddha Om Namaiti. Yuddha is not there in the when you are chanting in the next. Sarva Praharana Yuddha Om Namaiti. Okay. Dhanyavadah. Padma Narayan Vanamali. वनमाली गदीशार्ङ्गी शङ्खी चक्री चनन्तकी श्रीमान् नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति. Dhanyavadah. Panishri Kavirayani Panishri. Same Vanamali. Ram Mहोदय. Ram. Vanamali. वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति. Dhanyavadah. Rameshwari Kale Vanamali again. वनमाली गदी शारंगी शंखी चक्री च नंदकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति. Dhanyavadah. The only small input is I heard the Sharangi. It is not Sharangi. Ra is not there full. Sharangi, only half Ra. Sharangi. That's all. Otherwise, all the other things are perfectly okay. Dhanyavadah. With that, we will end our today's class. I know there were a few other people. I couldn't give chance. We are already 15 minutes late. As always, please continue chanting Vishnu Sahasranama and praying for the welfare of the world. Just by chanting Vishnu Sahasranama, it will remove the obstacles of the world. If you are not able to chant, listen to Vishnu Sahasranama. Even the listening will also get lot of positive strength into the world. Thank you. Dhanyavadah. In the next class, we will meet. Ram. Dhanyavadah.